सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि विद्याभवतु मे सदा। सर्वेषां मित्राणां स्वागतम्। बहुदिनतः वयम् एतान् श्लोकान् पठन्तः स्मः। प्रायशः 20-25 श्लोकाः समाप्ताः। 27 श्लोकाः अस्माभिः पठिताः। इदानीं मध्ये वयम् अग्रे गच्छामः। अग्रिम श्लोकः अस्ति। जनाः आगच्छन्तः सन्ति, इतोपि आगच्छन्तु। अस्तु। चलन्ति तारा रविचन्द्रमण्डलं चलेच्च मेरुर्विचलेच्च मन्दरः कदापि काले पृथिवी चलेच्च वै चलेत् न धर्मस्वजनस्य वाचिकम्। सुन्दरः श्लोकः। चलन्ति ताराः रविचन्द्रमण्डलं चलेत् च मेरुः विचलेत् च मन्दरः कदापि काले पृथिवी चलेत् च वै चलेत् न धर्मः सुजनस्य वाचिकम्। पुनरपि एकवारं पदविभागः। चलन्ति ताराः, ताराः इत्युक्ते नक्षत्राणि, ताराः रविचन्द्रमण्डलं चलेत् च मेरुः विचलेत् च, मेरुः विचलेत् च, त्रीणि पदानि सन्ति तत्र। चलेत् च मेरुः विचलेत् च मन्दरः कदापि काले पृथिवी चलेत् च वै चलेत् न धर्मः सुजनस्य वाचिकम्। अत्र पदविभागः कृतः एव वर्तते, भवन्तः द्रष्टुं शक्नुवन्ति। रविचन्द्रमण्डलमिति एकं पदं, केवलं ज्ञानार्थम् अत्र विभज्य दत्तं। रविचन्द्रमण्डलं चलेत् मेरुः विचलेत् च मन्दरः, सर्वं विभक्तमेव अस्ति अत्र, सर्वाणि पदानि सामान्यतः। केवलं चलेत् च मेरुः विचलेत् च, चलेत् च, चलेत् न, चले न धर्मः सुजनस्य वाचिकम्। कठिनपदार्थः। ताराः नक्षत्राणि, कदा अपि, अत्र कदा अपि इति अस्ति सन्धिः, सवलदीर्घसन्धिः। कदा अपि, कदाचिदपि, न कदापि इत्यर्थः। अत्र कदापि, अकस्मात्, कदाचित्, समटैम्स् इत्यर्थः। अत्र न इति अस्ति, न चलेत् इति। वाचिकं वचनं। पृथिवी भूमिः जानीमः, भूमिः भूः वसुधा धरणी इत्यादिकं पर्यायपदं वर्तते। अन्वयः। ताराः चलन्ति, नक्षत्राणि चलन्ति, वयं जानीमः, दृष्टवन्तः। नक्षत्राणि चलन्ति, ताराः चलन्ति, चलति चलतः चलन्ति। रविचन्द्रमण्डलं चलेत्, अत्र अस्ति रविचन्द्रमण्डलं चलेत्। मेरुः विचलेत्, मेरुपर्वतः, मेरुः विचलेत्। मन्दरः च चलेत्। किमर्थं महामहा आकारकाणि इति, तदपि चलनं भवितुमर्हति इति, चलेत् इत्यर्थे तत्र। कदा अपि काले पृथिवी च वै चलेत्, कदाचित् पृथिवी भूमिः अपि चलेत्। किन्तु अन्तिमवाक्यं किन्तु इति अत्र नास्ति श्लोके। किन्तु सुजनस्य वाचिकं, सुजनस्य वाचिकम् इत्युक्ते वचनं, वाक्यं, वचनं न चलेत्, धर्मः न चलेत्। अत्र क्षम्यताम्, अत्र धर्मम् इति अभवत्, धर्मः इति भवेत्। अत्र अन्वये धर्मम् इति टङ्कणं जातं, दोषपूर्णं। धर्मः न चलेत् इति भवेत्। सुजनस्य वाचिकं न चलेत्, धर्मं न चलेत्। अत्यन्त अवधानतया कुर्मः चेदपि कदाचित् अक्षरदोषाः कुत्रचित् अवशिष्यन्ते, क्षमा भवतु। धर्मः न चलेत्, सुजनस्य वाचिकं न चलेत्, धर्मः न चलेत्। पुनरपि ताराः चलन्ति, रविचन्द्रमण्डलं चलेत्। अत्र श्लोके विद्यमानानि एव पदानि अत्र अन्वयरूपेण। रविचन्द्रमण्डलं चलेत्, मेरुः विचलेत्,
मन्दरः च चलेत् कदापि कदाचित् काले कस्मिंश्चित् समये पृथ्वी अपि चलेत् भूमिः चलेत् किन्तु सुजनस्य वाचिकं सुजनः इत्युक्ते सज्जनः उत्तमजनस्य वचनं न चलेत् तथैव धर्मः न चलेत् इति अस्य अन्वयः। एतस्य भावार्थः नक्षत्राणि इतस्ततः चलेयुः ताराः चलन्ति इति अस्ति श्लोके। तस्य नक्षत्राणि इतस्ततः चलन्ति अस्माकम् अनुभव वेद्यमस्ति वयं दृष्टवन्तः नक्षत्राणि चलन्ति इतस्ततः चलन्ति ते। तथैव रविमण्डलं चन्द्रमण्डलं च चलेत् यदा कदापि चलनं भवितुम् अर्हति इति वयं दृष्टवन्तः। रविः सूर्यः प्रातः आगच्छति सायम् अस्तः भवति एवं चलति। एवमेव चन्द्रमण्डलमपि चलेत्। तथैव मेरुपर्वतस्य चलनं भवितुम् अर्हति कदाचित् चलनं भवितुम् अर्हति मेरुपर्वतः। मन्दरपर्वतः अपि कदाचित् चलेत्। कदा इति यदा स्पष्टता न भवति तदा एवं चित् प्रयोगः इति मया उक्तमस्ति पूर्वं। कदाचित् कश्चन पृच्छति कदा भवान् अस्माकं गृहम् आगच्छति इति। कदाचित् आगच्छामः कदा इति स्पष्टं नास्ति श्वः वा परश्वः वा अद्य वा मासान्तरं वा कस्मिन् दिने इति निर्दिष्टं नास्ति तदा वदामः कदाचित् आगमिष्यामि इति। एवम् अस्पष्टार्थे चित् प्रयोगः कदाचित् चलेत्। एवञ्च भूमिः अपि चलेत् वसुधायाः अपि चलनं भवितुम् अर्हति किन्तु सत्पुरुषाणां वाक् सत्पुरुषाणां सज्जनानां वाक् नाम वचनं तद् न कदापि चलति इत्युक्ते न चलति इत्यस्य अत्र तात्पर्यं किं वितता न भवति। वितता इत्युक्ते असत्यं न भवति। तैः यद् उक्तम् एकवारम् उक्तं तदेव पुनः पुनः इतस्ततः ते न परिवर्तयन्ति। अन्ये जनाः न अद्य एकं वदामः श्वः एकं वदामः अथवा अन्यथा वदन्ति अहं तथा नैव उक्तवान् एव इति वदन्ति। किन्तु सज्जनस्य वचनम् एवं विततं न भवति अथवा असत्यं न भवति। तथैव धर्मः अपि स्थिरः एव तिष्ठति। धर्मः अपि न चलति इत्यत्र स्थिरः एव तिष्ठति। सुजनस्य अन्य सर्वम् अवगतम् अत्र अस्माभिः। सज्जनस्य सत्पुरुषस्य वाक् कदापि न चलति। वयं पुराणेषु वा अन्य इत्यादि ग्रन्थेषु पठामः कश्चन ऋषिः भवति तपोमग्नः भवति एवं शापं ददाति अनन्तरं सः शापग्रस्तः अत्यन्तं विनयेन सः प्रार्थयति चेदपि तत् शापविमोचनं न भवति। तन्नाम सत्पुरुषस्य ऋषेः मुनिवर्यस्य यद् उक्तं वचनं तद् विततं न भवति। एकवारं दत्तं वचनं समाप्तं तद् अभवत् तस्य परिहारः भवितुम् अर्हति किन्तु तद् असत्यं न भवति। अत एव विततं सज्जनानां वचनम् असत्यं न भवति। सकृत् सकृत् नाम एकवारम् उक्तम् उक्तमेव। अत एव वचस्येकं कर्मण्येकं वचस्येकं साधूनाम् एकरूपता इति एकः सुभाषितमपि अस्ति। तथैव धर्मः अपि न चलेत्। धर्मः अपि न चलेत्। धर्मः नाम कः इत्यत्र बहु भवन्तः किं शब्दकोशं द्रष्टुमर्हन्ति। धर्मविषये एतावद् सुदीर्घं तत्र बहवः अर्थाः लिखिताः भवन्ति। अत्यन्तं सरलतया वक्तव्यं चेत् किन्तु आङ्ग्ल डिक्शनरी इत्यादिषु साक्षात् धर्मः इत्यस्य अनुवादः न उपलभ्यते इति वदन्ति। धर्मः इत्युक्ते सनातनधर्मः इति वदामः। अस्माकं यत् कर्तव्यं यद् पालनीयम् अत्यन्त सरलतया वक्तव्यं चेत् तत्र अस्माकम् एक कोशे एवं लिखितमस्ति। ज्येष्ठाः गृहे यद् आचारं वदन्ति एवं करणीयम् एवं न करणीयम् इति ज्येष्ठाः यद् एतत् समीचीनम् इति प्रशंसायुक्तं यद् वदन्ति सः आचारः एव धर्मः इति
किञ्चन सरलरूपेण वक्तुं शक्नुमः। अन्यथा धर्मः इत्यस्य बहु विस्तृतरूपेण वक्तव्यं भवति। अतः भवद्भिः तद् एकवारं सकृत् परिशीलितं चेत् वरं। धर्मः इत्युक्ते कः कः अर्थः लिखितः अस्ति ग्रन्थेषु इति। कर्तव्यम् इत्यर्थे सामान्यतः उपयोगम्। एषः मम धर्मः, मम कर्तव्यम्, एवं तथैव। अतः एतद् स्थिरः, एतद् यद् अस्ति तद् असत्यं वा विततं वा न भवितव्यं, तत् तथैव। अथवा ग्रन्थेषु यदुक्तम् अस्ति तद् असमीचीनम् इति न भवति, सः स्थिरः एव तिष्ठति। एवं सज्जनानां वचनं तथैव धर्मः, इदं द्वयं न चलेत्। असत् न चलति इत्युक्ते असत्यं न भवति इत्यर्थः। यथा अस्माकं जिह्वा अस्ति, जिह्वा तद् नियन्त्रयितुं न शक्यते, यदा कदापि यत्किमपि वदति जिह्वा। अतः किन्तु सज्जनानां वचनं तथा न, सकृत् उक्तं पुनः पुनः ते न परिवर्तयन्ति तेषां वचनम् इति अत्र तात्पर्यं। सत्पुरुषस्य धर्मस्य च माहात्म्यं वैशिष्ट्यम् अत्र वर्णितम् अस्ति अस्मिन् श्लोके। सत्पुरुषाणां स्वभावः तथैव धर्मः, एतस्य विषये अत्र कथनाय अन्यत् सर्वम् अत्र उक्तम्। ताराः चलन्ति, रविचन्द्रमण्डलं चलति, मेरुः चलति, मन्दरः चलति, कदाचित् पृथ्वी अपि चलति, किन्तु सुजनस्य सज्जनस्य वचनम् अपि च धर्मः कदापि न चलति, न कदापि चलति, न कदापि असत्यं भवति इति अत्र तात्पर्यम्। अग्रिम श्लोकं प्रति गच्छामः। नवविंशतितमः श्लोकः। ताराणां भूषणं चन्द्रो नारीणां भूषणं पतिः पृथिव्या भूषणं राजा विद्या सर्वस्य भूषणम्। अत्र अस्मिन् श्लोके विद्यायाः महत्त्वम् उक्तमस्ति। एवं विद्याप्रशंसा इति सुभाषितरत्नभाण्डागारम् उद्घाटयामः चेत् विद्याप्रशंसाय एव बहूनि सुभाषितानि, बहवः श्लोकाः उपलभ्यन्ते। एकैकमपि तत्र रत्नमेव। विद्यावान् विद्वान् सर्वत्र पूज्यते इति एव भवति। विद्यानामनकस्य रूपमधिकम् इति भवति। एवं विद्यायाः विषये बहवः श्लोकाः सन्ति, परन्तु अस्मिन् श्लोके अपि विद्याविषये उक्तमस्ति। तत्र नारीणां भूषणं पतिः इति अस्ति। नारीविषये अपि पूर्वतन कस्मिंश्चित् श्लोके आगतं, नारीरूपं पतिव्रतम् इति स्मरेयुः। अस्तु। ताराणां भूषणं चन्द्रः, नारीणां भूषणं पतिः, पृथिव्या भूषणं राजा, विद्या सर्वस्य भूषणम्। सर्वम् अत्र विभक्तमेव अस्ति, पदानि विभक्तानि एव सन्ति। ताराणां भूषणम्, अत्र ताराणां भूषणं चन्द्रः, नारीणां भूषणं पतिः, पृथिव्याः भूषणं राजा, विद्या सर्वस्य भूषणम्। कठिनपदार्थः इत्यपि कठिनं न, कठिनमिति मत्वा अत्र लिख्यते। अतः ताराः वयं जानीमः अत्यन्तं सरलमस्ति, किञ्चित् किमपि लेखनीयमिति अत्र किञ्चित् एव लिखितमस्ति। ताराणां नक्षत्राणां भूषणम् अलङ्कारः। अन्वयः। चन्द्रः ताराणां भूषणं, नक्षत्राणां भूषणं चन्द्रः। अत्र आकाशे बहूनि नक्षत्राणि भवन्ति, चन्द्रः तेषां मध्ये राजा इव तत्र सः राजते। अतः चन्द्रः अस्ति चेत् भूषणं, ताराणां भूषणं चन्द्रः। पतिः नारीणां भूषणं, स्त्रीणां महिलानां पतिः भूषणं। पतिः अस्ति चेत् तस्याः गौरवम् इत्यर्थः। राजा पृथिव्याः भूषणं, पृथ्वी अस्ति, भूमिः अस्ति, तस्य पालनं कर्तव्यं। यदि राजा नास्ति अराजकता भवति, कोऽपि प्रष्टा नास्ति, सर्वेपि राजानः, तदा देशस्थितिः अत्यन्तम् असहनीया भवति। तदा पृथिव्याः भूषणं राजा। इदानीं राजस्थाने
मन्त्री भवति, प्रधानमन्त्री वा मुख्यमन्त्री वा भवति। एवं राजा पृथिव्याः भूषणं, विद्या सर्वस्य भूषणम्। सर्वस्य सर्वस्य जनस्य इति वक्तुं शक्यते। सर्वस्यापि अत्र तथैव उक्तमस्ति, चन्द्रः ताराणां भूषणं कर्तृकम् एवं पतिः नारीणां भूषणं, राजा पृथिव्याः भूषणं, विद्या सर्वस्य भूषणं, सर्वस्य जनस्य इति वक्तुं शक्यते। एवं ताराणां भूषणं चन्द्रः, नारीणां भूषणं पतिः, पृथिव्याः भूषणं राजा, विद्या सर्वस्य भूषणम् अस्ति अथवा भवति इति वक्तव्यं। तत्र क्रियापदम् अध्याहार्यम्। अत्यन्तं सरलमस्ति, अत्र बहु भावार्थः तथापि पश्यामः। चन्द्रकारणात् ताराः शोभन्ते। चन्द्रस्य कारणतः, चन्द्रस्य निमित्तं ताराः नक्षत्राणि आकाशे विराजन्ते, शोभन्ते। पतिः अस्ति चेत् नारी शोभते, अन्यथा न शोभते इति। परन्तु इदानीं कालः किञ्चित् भिन्नः अस्ति, तथापि एषः विषयः अस्माभिः अङ्गीकरणीयः। पतिः अस्ति चेत् नारी शोभते इति श्लोके लिखितमस्ति। पृथिव्या भूषणं राजा, राज्ञः अस्तित्वेन राजा अस्ति चेत्, तस्य अस्तित्वं नाम सः अस्ति चेत् पृथिवी शोभते, धरणी अथवा वसुधा शोभते। सर्वेषाम् अलङ्कारप्राया भवति विद्या। भूषणम् इत्यस्य अलङ्कारः इति, भूषा इत्यपि उच्यते अथवा भूषणम् इत्युच्यते। सर्वेषां जनानाम् अलङ्कारप्राया भवति विद्या। पूर्वमपि विद्याविषये आगतं। विद्या अस्ति चेत् सः यत्र कुत्रापि गत्वा कार्यं साधयितुं शक्नोति। अतः तस्य स्वदेशः विदेशः इति नास्ति इति कस्मिंश्चित् श्लोके विषयः आगतः। सर्वेषामपि अलङ्कारप्राया भवति विद्या। अतः विद्या अस्ति चेत् अत्यन्तं सः सर्वं साधयितुं शक्नोति इत्यर्थः। अत्र विद्यायाः महत्त्वं सूचितम्। एवं पुनरपेकवारं, ताराणां भूषणं चन्द्रः, नारीणां भूषणं पतिः, पृथिव्याः, पृथिवी इति स्त्रीलिङ्गं, षष्ठी एकवचनं, तत्र सर्वत्रापि षष्ठी एकवचनं, ताराणां, नारीणां, पृथिव्याः, सर्वस्य इति षष्ठी अस्ति। पृथिव्याः राजाभूषणं, विद्या सर्वस्य भूषणं, सर्वस्य जनस्यापि विद्याभूषणम्। अतः अत्र किमुक्तं पूर्वतनश्लोके, सज्जनस्य धर्मस्य च महत्त्वं निरूपितम्। अत्र विद्यायाः माहात्म्यम् उक्तम्। अत्र विद्यायाः महत्त्वं सूचितम्। सरलः अस्ति, अग्रे गच्छामः। 30तमः श्लोकः। त्यज दुर्जन संसर्गं भज साधु समागमं, कुरु पुण्यमहोरात्रं स्मर नित्यमनित्यताम्। त्यज दुर्जन संसर्गं, दुर्जनस्य संसर्गः नाम सहवासः। त्यज दुर्जन संसर्गं भज साधु समागमं, कुरु पुण्यम् अहोरात्रं स्मर नित्यम् अनित्यताम्। अत्यन्त सामान्यानां कृते कथं श्लोकाः अत्र रचिताः, अत्यन्त विशेषविषयाः सन्ति। सरलतया जनैः अवगन्तव्यं, तदर्थं महान् विषयः अत्यन्तं सरलतया निरुक्तः। त्यज दुर्जन संसर्गम्, एकं पदम् अत्र पदविभागे विभज्य लिखितं। दुर्जनस्य संसर्गः, त्यज दुर्जन संसर्गं भज साधु समागमं, कुरु पुण्यम् अहोरात्रं, पुण्यम् अहोरात्रम्, एवं पदविभागः। पुण्यम् अहोरात्रं स्मर नित्यम् अनित्यताम्, नित्यम् अनित्यताम्। अन्वयः, दुर्जन संसर्गं त्यज, त्वं त्यज इति। तत्र किं कर्तृकं, त्यज इति मध्यमपुरुष अस्ति, पुरुषः अस्ति इत्यतः तत्र त्वम् इत्येव। यदि गच्छामि पठामि इति भवति तर्हि उत्तमपुरुषः एव, एतत् ज्ञायते अस्माभिः, अध्याहारः।
त्यज इत्युक्ते त्वं दुर्जनसंसर्गं त्यज, साधुसमागमं भज, अहोरात्रं पुण्यं कुरु, नित्यम् अनित्यतां स्मर। पुनरपि एकवारं, दुर्जनसंसर्गं त्यज, साधुसमागमं भज, अहोरात्रं पुण्यं कुरु, अनित्यतां नित्यं स्मर। संसर्गः सहवासः, दुर्जनः दुष्टाः जनाः, साधु इत्युक्ते उत्तमः जनः इत्यर्थः। अत्र साधु इत्युक्ते एवं सन्यासी इति अर्थः इति न, साधु समागमः। यथा दुर्जन अत्र अस्ति, अत्र सज्जन इति। समागमः इत्युक्ते सहवासः। अहोरात्रं, डे एंड नाइट इति वदामः, दिवासमये रात्रिसमये सर्वदा इत्यर्थः। अहोरात्रं पुण्यं कुरु, नित्यं सर्वदा अनित्यतां स्मर। सर्वमपि लोट् लकार मध्यमपुरुष एकवचन। दुर्जनसंसर्गं त्यज, साधुसमागमं भज, अहोरात्रं पुण्यं कुरु, अनित्यतां नित्यं स्मर। कश्चन कञ्चित् उद्दिश्य वदति, किं करणीयम् इत्युक्ते दुर्जनसंसर्गः त्यज्यताम्। एतादृश कथा प्रायः कथावल्यार्यामपि आसीत् इति स्मरणं मम। अस्तु, वयं नीतिं जानीमः। दुष्टानां सहवासं त्यजतु भवान्, अथवा त्वं त्यज। दुष्टानां, दुर्जनानां, नीचानां संसर्गः, सहवासः अथवा समागमः, इति सर्वाणि पर्यायपदानि। संसर्गं त्यज अथवा त्यजतु। साधुसमागमं भज, सज्जनानां सहवासं प्राप्नोतु, करोतु, सेवां करोतु इति। साधुसमागमं भज, किं करणीयं? दुर्जनानां सहवासः त्यक्तव्यः, सज्जनानां सहवासः करणीयः। साधुसमागमं भज, समागमः सहवासः। अहोरात्रं सर्वदा इत्यर्थः। पुण्यकार्यं करोतु, पापकार्यं न करोतु इति तात्पर्यं। तत्र सर्वदा पुण्यकार्यं करोतु, तेन अग्रिमजन्मनि, अग्रिमलोके उत्तम सद्गतिः प्राप्यते इति। अतः सदा सर्वदापि पुण्यकार्याणि एव क्रियन्तां, पुण्यकार्यमेव करोतु भवान्, पुण्यकार्यं कुरु, त्वं पुण्यं कुरु। पुण्यम् इत्युक्ते पुण्यकार्यम् इत्येव, पुण्यकार्येण पुण्यं सम्पाद्यते। अनित्यतां नित्यं स्मर, अथवा नित्यम् अनित्यतां, कथं वा उच्यतां, नित्यम् अनित्यतां स्मर। सर्वदा वयं वदामः खलु, प्रतिदिनम् अथवा प्रतिनित्यम्। अनित्यता, अनित्यता इत्युक्ते किं? नित्यस्य विरुद्धपदं, न नित्यं। शाश्वतम् अशाश्वतं, तथैव नित्यम् अनित्यं, सर्वम् अस्थिरम्। अस्माकं शरीरम् अस्थिरं, कदा किं भवति न ज्ञायते, कदा वयं श्वः किं भवति वा, कदा कस्य श्वः किं भविष्यति न जानाति इत्येव कश्चन श्लोकः भवति। एवम् अनित्यता, सर्वदा न ज्ञायते कदा किं भवति इति। अद्य सम्यक् तिष्ठामः, श्वः अनारोग्यं भवति वा, कश्चन मृतः भवति वा, किमिति न ज्ञायते। अतः एतत् सर्वमपि अनित्यम् अशाश्वतं। तथापि वयं सर्वं शाश्वतम् इति मत्वा वयं व्यवहरामः, तथैव भावयामः, तथैव जीवामः, आशया जीवामः। अत एव शङ्कराचार्याणां तत्र भजगोविन्दम् इति, तदपि न मुञ्चत्याशा पिण्डम् इति अत्यन्तं सुन्दरं भवति। अत्यन्तं वृद्धः भवति, तथापि एवम् आशा भवति। एवम् अस्माकं मानवानां, मनुष्याणां तद् एकः सहज स्वभावः, एवम् आशा भवति। अनित्यतां नित्यं स्मर, सर्वदा। एतां नाम सर्वं वेदान्तविषयः। सर्वम् अनित्यं, सर्वम् अशाश्वतं, शाश्वतं किम् अस्ति इति तादृशभावः प्रतिदिनमपि अथवा सर्वदा अपि अनित्यता, अनित्यम् इति स्मर्यताम्। अतः यदि अनित्यम् इति स्मर्यते तदा दुःखं न भवति। अद्येवमस्ति, श्वः किं भवति वा इति, अन्यथा आशया एतद् न प्राप्तम् इति दुःखं भवति। सर्वं दुःखस्य
कारणमेव दुर्जनसंसर्गं त्यजतु त्यज्यतां साधुसमागमः क्रियताम् अहोरात्रं पुण्यं क्रियतां नित्यं अनित्यता अनित्यता स्मर्यताम् एवं रीत्या उक्तं स्मर्यताम् इत्युक्ते स्मरतु इत्यर्थः एवं कर्मणि प्रयोगे उक्तं तावत् दुर्जनसंसर्गं त्यज साधुसमागमं भज अहोरात्रं पुण्यं कुरु अनित्यतां नित्यं स्मर एवं कश्चन वदति तस्य उक्तः एव भावार्थः तथापि एकवारं पठितुं शक्यते भवान् दुष्टानां सहवासं त्यजतु यदि त्यज इति वदामः तर्हि त्वम् इति प्रयोक्तव्यं त्वं दुष्टानां सहवासं त्यजतु सज्जनानां सहवासं करोतु अहर्निशं नाम प्रतिक्षणं सर्वदा पुण्यकार्याणि करोतु सर्वं अशाश्वतम् इति सर्वदा स्मरतु किमपि शाश्वतं न इति सदा स्मरतु नित्यं स्मरतु इति तात्पर्यम् वयं सामान्यतः एतदर्थमेव सम्भाषणशिबिरे भवान् इत्यस्य प्रयोगं कुर्मः तन्नाम त्वम् इति न करणीयमिति न किन्तु त्वम् इति वयं 10 दिनेषु 20 घण्टासु एकं सम्भाषणं पाठनीयं चेत् सम्भाषण प्रणाल्यां सह आगच्छेत् छात्रः इत्युक्ते अत्यन्तं सरलतया सीमितपदानामेव उपयोगेन सः यथा संस्कृतसम्भाषणं कुर्यात् तदर्थं प्रयत्नः यत्नः करणीयः इत्युक्ते एतादृश उपायाः चिन्तनीयाः तदर्थम् अत्र सर्वदा भवान् इति भावार्थे एवं भवान् इति लिखितं यतः करोतु इति कथनं सर्वत्र सरलम् अन्यथा सर्वत्र भिन्न भिन्न रूपाणि भवन्ति कुरु इति भवति वद इति भवति गच्छ इति भवति एवं इत्यादि निवारयितुम् एवं तत्र भवच्छब्दस्य प्रयोगः सज्जनानां सहवासं करोतु अहर्निशं पुण्यकार्याणि करोतु सर्वम् अशाश्वतमिति सदा स्मरतु इति अस्य श्लोकस्य भावार्थः कोऽपि हस्तम् उन्नीतवान् अनन्तरं वदामि पूर्णिमा भगिनी अनन्तरं प्रश्नः अग्रिमश्लोकं प्रति गच्छामः वयम् दानेन पाणिर्न तु कङ्कणेन स्नानेन शुद्धिर्न तु चन्दनेन मानेन तृप्तिर्न तु भोजनेन ज्ञानेन मुक्तिर्न तु मुण्डनेन इति 31तमः श्लोकः दानेन पाणिः न तु कङ्कणेन स्नानेन शुद्धिः न तु चन्दनेन मानेन तृप्तिः न तु भोजनेन ज्ञानेन मुक्तिः न तु मुण्डनेन ततः पूर्वम् अत्र एकं विषयं वदामि इदानीं वयं 30तमे श्लोकं समापितवन्तः ये भवन्तः पठन्तः सन्ति कक्षाम् अटेण्ड् कुर्वन्तः सन्ति सर्वस्य समाप्ति अनन्तरं प्रायः इतोपि मासद्वयं त्रयं भविष्यति अनन्तरं काचित् परीक्षा भविष्यति एवं तदर्थं तत्र केचन प्रश्नाः भवन्ति भवन्तः इदानीमेव एतेषां श्लोकानाम् अथवा एतेषु श्लोकेषु के प्रश्नाः भवितुम् अर्हन्ति इति तत्तद्दिने अथवा तत्तस्मिन् सप्ताहे एकत्र विलिख्य स्थापयन्ति चेत् भवताम् अन्ते सरलं भवितुम् अर्हति पूर्वतन कोर्स् इत्यादिकं भवद्भिः दृष्टं सामान्यतः तत्र किं वदामः टिक्किंग एव भवति 4 उत्तराणि दीयन्ते तादृशमेव भवति सामान्यतः दीर्घ उत्तरं न भवति अतः तथापि अत्र तेजदुर्जन संसर्गं भज साधु समागमम् इति साधु समागमं डैश रिक्तस्थानं पूरयत एवं भवितुम् अर्हति भज
इदानीं साधु समागमं भज त्यज कुरु अथवा इति त्यज इति न युज्यते। अत्र साधु समागमं भज इत्येव वक्तव्यं, त्यज इति न युज्यते, किन्तु कुरु इति युज्यते। अतः एतादृश उत्तरद्वयं यथा नागच्छेत् तथैव अस्माभिः दीयते। एतादृश प्रश्नान् सम्भाव्य अथवा निर्माय अभ्यासं कुर्वन्तु इति मम निवेदनम्। एवं प्रश्नः भवितुम् अर्हति अथवा पर्यायपदं भवितुम् अर्हति, विरुद्धपदं भवितुम् अर्हति, अथवा किमपि लिङ्गवचन तादृशं भवितुम् अर्हति। पूर्वं ये प्रश्नाः दत्ताः तादृशमेव भवति सामान्यतः, अत्यन्तं क्लिष्टमिति तु न भवति। अतः एवं 14,100 अन्ते एककाले करण अपेक्षया तत्तद्दिने एकत्र विलिख्य तादृशप्रश्नानां निर्माणं कृत्वा एकसङ्ग्रहं कुर्वन्ति चेत् भवतां तत्र सुखकरं स्यात् इति अहं भावयामि। तद् मम निवेदनम्। अन्ते पुनः रिविजन् इति पुनस्मारणमिति क्रियते, तथापि यत् करणीयं तद् भवद्भिरेव कर्तव्यम्। अतः पुनः बहु पूर्वं पठितस्य, मासत्रयात् पूर्वं पठितस्य कदाचित् स्मरणं न भवति चेत् क्लेशः। तदर्थम् एकत्र विलिख्य स्थापनं वरम् इति अहं भावयामि। अथवा टैप् कृत्वा वा विलिख्य स्थापनम् उत्तमं। कीदृशाः प्रश्नाः भवितुम् अर्हन्ति इति। इदानीम् अग्रिमश्लोकं गच्छामः। दानेन पाणिः न तु कङ्कणेन, स्नानेन शुद्धिः न तु चन्दनेन, मानेन तृप्तिः न तु भोजनेन, ज्ञानेन मुक्तिः न तु मुण्डनेन। सर्वत्र पाणिः न पाणिर्न विसर्गसन्धिः, शुद्धिः न शुद्धिर्न, तृप्तिः न तृप्तिर्न, मुक्तिः न मुक्तिर्न। अत्रापि भवति अथवा अस्ति, भवति इति वक्तुं शक्यते। क्रियापदं पदविभागः। कठिनपदार्थः दत्तः अस्ति, सर्वे जानन्ति। हस्तः, करः, पाणिः इत्युक्ते मानः, गौरवः। दानेन पाणिः न तु कङ्कणेन, स्नानेन शुद्धिः न तु चन्दनेन, मानेन तृप्तिः न तु भोजनेन, ज्ञानेन मुक्तिः न तु मुण्डनेन। पाणिः दानेन शोभते न तु कङ्कणेन। अत्र भवति इति अत्र सम्यक् न भवति। अस्मिन् वाक्ये पाणिः नाम हस्तः। अतः केचन तत्र संस्कृतेन विवाहस्य आह्वानपत्रिका क्रियते, तत् पाणिग्रहण महोत्सवः इत्यपि एवं लिख्यते। तत्र पाणिः इत्युक्ते हस्तः। दाने पाणिः दानेन शोभते। अस्माकं हस्तौ स्तः। वयं दानं कुर्मः चेत् अस्माकं हस्तः शोभते, न तु कङ्कणेन, एवं कङ्कणधरणेन। अत्र एवं पुनः प्रश्नः नास्ति, महिलाः एव कङ्कणं धरन्ति, पुरुषाः न धरन्ति, तर्हि कथमिति एवं तथा प्रश्नः न कर्तव्यः। तत्र सौन्दर्यार्थं, भूषणार्थं हस्ते कङ्कणं ध्रियते, किन्तु तदेव न, सा एव शोभा न। वस्तुतः दानं करणीयम्। अत्र दानस्य माहात्म्यम् उक्तं, कङ्कणं न धरणीयम् इति आशयः न। अत्र दानस्य महत्त्वं, दानं करणीयम् इति, पुण्यकार्यम्। दानेन हस्तः पाणिः शोभते, तैव दानेन पाणिः शोभते न तु कङ्कणेन, कङ्कणेन तु न शोभते इति। कङ्कणेन तु न शोभते, पाणिः दानेन शोभते, कङ्कणेन तु न शोभते। तथैव शुद्धिः स्नानेन भवति, स्वच्छता स्नानेन भवति न तु चन्दनेन। शरीरस्य स्वच्छता, वयं प्रतिदिनं स्नानं कुर्मः, किन्तु स्नानकरणं विना केवलं चन्दनलेपनेन शुद्धिः न भवति, अपि तु स्नानेन भवति इति। तत्रापि अस्मिन् श्लोके एवमस्ति, तत्रापि एवं
इतोपि मूलं गच्छामः चेत् केवलं शरीरस्य शुद्धिः न मनसः शुद्धिः भवेत् तद् स्नानम् इति एवं तथापि उच्यते। अस्तु, अत्र स्नानेन शुद्धिः चन्दनेन तु न शुद्धिः इति। स्नानं कृत्वा चन्दनं लेप्यते चेत् अन्यत्, केवलं चन्दनं लेप्यते चेत् अथवा स्नानं न क्रियते पर्फ्यूम् स्थाप्यते सुगन्धः आगच्छति, एवं क्रियते चेत् अतः स्नानेन शुद्धिः चन्दनेन न। मानेन तृप्तिः, अस्माकं तृप्तिः भवति। कथं तद्? मानेन गौरवं प्राप्नुमः चेत् महती तृप्तिः भवति, समाधानं भवति, न तु भोजनेन। यः बुभुक्षितः अस्ति, बुभुक्षा अस्ति, तस्य भोजनम् आवश्यकं, किन्तु भोजनमात्रेण भोजनं दत्वा तस्य निन्दनं क्रियते चेत् किं सन्तोषः भवति वा, तृप्तिः भवति वा इति प्रश्नः। अतः भोजनदानेन तृप्तिः न, अतः भोजनेन तृप्तिः न, अपि तु मानेन गौरवेण तृप्तिः। केनचित् वा स्यात्, केनचित् वा दातव्यं स्यात्, एवं स्वीकरणीयं स्यात्। अतः गौरवं दानम् आदानं प्रदानं भवेत्। गौरवं स्वयं वयं गौरवं क्रेतुं न शक्नुमः, वस्तूनि क्रेतुं शक्नुमः आपणं गत्वा, किन्तु गौरवं तु सम्पादनीयं भवति अस्माभिः। यदि उत्तमकार्याणि क्रियन्ते, सौजन्येन व्यवह्रियते, तर्हि गौरवं स्वयं प्राप्यते। मानेन तृप्तिः न तु भोजनेन। ज्ञानेन मुक्तिः मुण्डनेन न। ज्ञानेन बहु ज्ञानं सम्पादयामः तदा मोक्षः प्राप्यते। मुक्तिः इत्युक्ते मोक्षः प्राप्यते, किन्तु मुण्डनेन, मुण्डनम् इत्युक्ते भवन्तः जानन्ति, सर्वकेशं कर्तयित्वा मुण्डनं क्रियते, तथा करणमात्रेण ज्ञानं नास्ति, ज्ञानं न सम्पादितं, किन्तु मुण्डनं क्रियते चेत् मोक्षः इति न भवति। तत्तु ज्ञानसम्पादनेन, ज्ञानं सम्पाद्य कथं व्यवहरणीयम् इत्यादिकं सर्वं विचिन्त्य ज्ञात्वा अधीत्य तदनुगुणं व्यवह्रियते चेत् तदा तस्य मुक्तिः मोक्षः इति। एवं मुण्डनेन मुक्तिः न, अपि तु ज्ञानेन इति अस्य श्लोकस्य तात्पर्यम्। यदि मोक्षः मुण्डनमात्रेण प्राप्यते, सर्वेपि मुण्डनमेव अकरिष्यन्, तथा नास्ति। अतः मोक्षः प्राप्यते वा न वा न ज्ञायते, अस्माकं बैलेन्स् कियत् भवति तत्र इति। पापं पुण्यं भवेत् तत्र समं, तदा एव दानेन पाणिर्न तु कङ्कणेन, कङ्कणधरणेन हस्तस्य वास्तविकशोभा न। वस्तुतः शोभा, वस्तुतः भूषणं, वस्तुतः अलङ्कारः, वस्तुतः सौन्दर्यं कथं भवति हस्तस्य? तत्तु दानकर्मणा। दानकर्म कुर्मः चेत्, दानकार्यं क्रियते चेत् हस्तस्य शोभा, भूषणम्, अलङ्कारः, सौन्दर्यं। चन्दनलेपनमात्रेण शरीरे सर्वत्र चन्दनं लेपयामः चेत् शरीरं शुद्धं न भवति, अपि तु किं करणीयं? स्नानं करणीयं। स्नानेन एव शुद्धिः भवति, अपि तु स्नानेन एव भवति। किं भवति? शुद्धं भवति। मानेन, केवलेन भोजनेन तृप्तिः न भवति। भोजनकरणात् तृप्तिः न, किन्तु अपि तु गौरवप्राप्त्या महती तृप्तिः जायते। गौरवं प्राप्नुमः चेत् तृप्तिः भवति, जायते इत्युक्ते भवति। मुण्डनं कृतं चेत् मोक्षः न, ज्ञानसम्पादनेन मोक्षप्राप्तिः भवति। अस्य तात्पर्यम् अस्य श्लोकस्य। शुद्धिः न शुद्धिर्न, पाणिः न पाणिर्न, तृप्तिः न तृप्तिर्न, मुक्तिः न मुक्तिर्न इति विसर्गसन्धिः। अस्तु, अद्य 4 श्लोकाः अभवन्।
प्रश्नाः अधिकाः न सन्ति चेत् पुनः अपि वयम् एकं श्लोकं पठितुं शक्नुमः। यदि सन्देहः अस्ति तर्हि तदेव अनुवर्तयामः, यदि समयः अस्ति अग्रे पश्यामः। इदानीं यदि सन्देहः अस्ति अन्यथा अहं पुनः अनुवर्तयामि एकम्। हा, पूर्णिमा भगिनी। नमस्ते भगिनी। नमस्ते भगिनी। 30तमे श्लोके एकः वाक्यम् अस्ति। एकं वाक्यमस्ति। स्मर नित्यम् अनित्यताम् इति अस्ति खलु। अनित्यतां किमर्थं स्मर्तव्यं, नित्यतां स्मर्तव्यम् इति अहं चिन्तयामि। किमर्थम् अत्र भवत्याः प्रश्नः सम्यक् अस्ति। अनित्यतम् इत्युक्ते एतत् सर्वं वेदान्तविषयः अस्ति। एतत् किमपि शाश्वतं न। इदानीं वयं किमपि धनसम्पादनं कुर्मः, गृहं कुर्मः, सर्वं मदीयं मदीयं बहु मम मम इति मामक भावः अथवा अहम् इति, अहम् इत्यपि एतत् सर्वं बहुधा चिन्तयामः। परन्तु एतत् सर्वं शाश्वतं वा? अहं श्वः किं भवेयम्? एतादृश सहस्रकोटिजनेषु अहं कः? एक सामान्य मानवः। कदा किं भवति वा, रोड् मध्ये गच्छामि, आक्सिडेण्ट् भवति वा, किं सर्वम् अनिश्चितं। तथापि वयं मम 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 इति एवं चिन्तयामः खलु। अनित्यम् इति सर्वदा स्मर्यते चेत् किमपि टेन्शन् नास्ति, किमपि नास्ति, आराम भवितुं। तद् वेदान्तविषयः अस्ति। पुण्यकार्यं पूर्वमपि एकः श्लोकः आगतः आसीत्। अनित्यतां स्मृत्वा सदा अधिकं पुण्यकार्यं कुर्वन्तु इति कश्चन श्लोकः आसीत् तत्रैव। मृत्योः गृहीत इव केशेषु मृत्युना धर्मम् आचरेत् इति आदौ प्रथमकक्षायामेव आसीत् इति मन्ये। तथा अन्या काचित् मध्ये वदन्ती अस्ति तत्र। भगवद्गीतायामपि अस्ति खलु महोदये, मामका पाण्डवा चैव किमु कुर्वद सञ्चय। विदुरनीति अपि सः श्रुतवान् धृतराष्ट्रः, पुनरपि सः उक्तवान्। कृपया अहम् एवं चिन्तयामि, एकः यदा वदति कृपया अन्यः न वदतु। एतत् किमर्थं श्वेता भगिनी? अन्यस्य डिस्टर्ब् न भवतु। ಶ್ವೇತಾ ಇದ್ದೀರಾ? ಭಗಿನಿ ಅಲ್ಲಿ ಒಬ್ರದ್ದು ಮುಗಿಲಿ, ಅದು ಗೊತ್ತಾಗ್ತಿಲ್ಲ ನನ್ಗೆ ಯಾಕೆ ಹಾಗೆ ಆಗ್ತಾ ಇದೆ ಅಂತ. ಅಲ್ಲಿ ಅವ್ರು ಹೇಳ್ತಾ ಇರುವಾಗಲೇ ಇನ್ನೊಬ್ರು ಶುರು ಮಾಡಿದ್ರು. ಓಕೆ ಭಗಿನಿ, ಓಕೆ ಓಕೆ. ಹಾ, ಅವ್ರೆಲ್ಲಾರ್ಗು ಇದ್ ಮಾಡೋದ್ ಬೇಡ. ಸರಿ. ಹಾ, ಪೂರ್ಣಿಮಾ ಅಸ್ತಿ ವಾ ಲೈನ್ मध्ये? ಪೂರ್ಣಿಮಾ ಅವಗತವತಿ ವಾ? ಗೊತ್ತಾಯ್ತಲ್ವಾ? ಗೊತ್ತಾಯ್ತು ಭಗಿನಿ. ಚಿಂತನೀಯಂ ಇತಿ ಅರ್ಥೇ अस्ति तस्मिन् अर्थे अस्ति। तन्नाम इदानीम् एवं न चिन्तनीयं तर्हि किं वैराग्यं वा, अस्माभिः सन्यासः स्वीकरणीयं वा, एवं किमपि नास्ति। तत्र सर्वम् अनित्यम् इति यदि स्मर्यते, इदानीं देशे वा भवतु, कुटुम्बे वा भवतु, कलहः अन्य सर्वं भवति खलु। परन्तु एवं चिन्तयामः चेत् कुत्रापि किमपि न भवति। ओ, सर्वं रामराज्यं, सर्वं सुष्ठु भवति इति भावयामः। तत्तु स्वप्नः एव। वयम् एतत् सर्वदापि उपदेशः इन्क्लूड् मामपि योजयित्वा, उपदेशः सरलः, आचरणं कष्टं सर्वदापि। अन्यान् एवं करोतु इति वक्तुं सरलं, स्वयम् आचरणं कष्टम्। सत्यम्। अत एव बालाः अपि अस्माभिः उक्तं न कुर्वन्ति, अस्माभिः कृतं कुर्वन्ति, अनुकरणं कुर्वन्ति। धन्यवादः। विजयलक्ष्मी भगिनी, किमपि प्रश्नः अस्ति वा? विजयलक्ष्मी भगिनी, विजया? अस्तु अस्तु, अन्यः। श्वेता, अन्य महोदये, अत्र अनित्यत्वम् इति विषये एव मया अपि उक्तं। तत्र अस्ति चेत् विषये चिन्ता नास्ति, प्रश्नः अस्ति वा इति। प्रश्नः एतत् रिलेटेड् इन्फर्मेशन् ओन्लि मया अत्र दत्तं। अस्तु, चिन्ता नास्ति।
हा धन्यवादः। हा श्रीरञ्जिनी श्री माधवी कुलकर्णी अस्ति। दीपक महोदय। हा नमस्कार महोदय। नमस्ते। अनित्यतां शब्दस्य मूल शब्द किं, तथा अनित्यतां कः विभक्ति कस्य विभक्ति अस्ति? अनित्यता इति स्त्रीलिङ्गम् अस्ति। अनित्यता नित्यम् इति वदामः चेत् नपुंसकलिङ्गं नित्यं। तत्र यथा इदानीं जनता इति भवति स्त्रीलिङ्गं, प्रामुख्यम् इति भवति, प्रमुखता इति भवति। तस्मिन्नेव पदे प्रत्ययः भिन्नः भवति। तदा तस्मात् कारणात् तत्र नित्यता इति स्त्रीलिङ्गं, ताम् इति द्वितीय एकवचनं, स्त्रीलिङ्ग द्वितीय एकवचनं। आम् महोदय, धन्यवादः। हा अस्तु। अत्र अहम् उपविष्टवती अस्मि इत्युक्ते पाठयितुम् अहं सर्वज्ञा इति न अर्थः। न कोऽपि न हि कोऽपि सर्वज्ञः जगति। मम अपेक्षा सिन्धौ बिन्दुरिव अहम् अत्र भवामि, तावदेव। सर्वम् अहं जानामि इति न चिन्तयन्तु। अहं यत् जानामि तावत् पाठयितुं शक्नोमि। श्रीरञ्जिनी श्रीरञ्जिनी अस्ति वा? राजगोपाल महोदय। हा महोदय अस्ति वा? एकनिमिषं जस्ट मिनिट ओके। मण्डलम् इत्युक्ते किं? मण्डलम् इत्युक्ते तत्र स्फियर् गोलाकारम्। आमां मण्डलं सत्यम्। ओ थैंक यू। तदेव। अन्यः कोऽपि नास्ति चेत् वयम् अग्रिम नमस्कारः भगिनी। नमस्कारः। अहं श्रीरञ्जनी अस्मि। श्रीरञ्जनी रञ्जनी। नित्यम् अनित्यतां यः स्मर अनित्यतां अनित्यतां मन्ये ईश्वरं स्मर। न अनित्यताम् इत्युक्ते ईश्वरम् इति न। ईश्वरः स्मर्तव्यः, तत्तु सर्वदा भगवान् स्मर्तव्यः। नित्यम् अनित्यता इत्युक्ते अनित्यता न नित्यता। एतत् नित्यम् इत्युक्ते सर्वदा इत्यर्थः। फस्ट् नित्यम् अस्ति खलु, प्रथमपदं तद् सर्वदा आल्वेस् इत्यर्थः। अनित्यता इत्युक्ते किमपि शाश्वतं न, स्थिरं न इत्यर्थः। अनित्यता इत्यस्य अर्थस्य अर्थभेदः अस्ति। तत्र अर्थभेदः अस्ति। तत्र अनित्यता इत्युक्ते किमपि स्थिरं न इति तस्मिन् अर्थे स्वीकरणीयम्। अनित्यता यत् किमपि स्थिरं न इति चिन्तयतु, इति स्मरतु सर्वदा इति अर्थः। अतएव अत्र भावार्थे अशाश्वतं, शाश्वतम् इत्युक्ते स्थिरं। किं स्थिरम् अस्ति? आत्मा स्थिरं स्यात्, अस्माकं शरीरं स्थिरं न। वयं 80 इयर्स् 100 वर्षाणि जीवामः, अनन्तरम् अस्माकं डेड् बाडि भवति, अनन्तरं दहनं कुर्वन्ति। अस्माकं शरीरं स्थिरं न, अनित्यम्। अस्माकं शरीरम् अनित्यं, सर्वमेव अनित्यं। ब्रह्मं मात्र नित्यं किल वा? सत्य जगन्मिथ्या इति सत्यं, तथैव। अतएव मन्यं भगिनी, श्रूयते वा? श्रूयते। ब्रह्मम् अपि नित्यताम् इति मन्यं वा? चिन्तनीयं वा इत्या? तदर्थं वेदान्तं पठतु, वेदान्तशास्त्रम्। अहं न वेदान्तशास्त्री, अहमत्र भाषाभ्यासः साहित्यशास्त्रं मया अधीतं। बहु वेदान्तविषये चिन्तनीयं चेत् अहमपि न जानामि। ब्रह्मणः विषये वदतु इत्युक्ते एषा वेदिका न। अस्तु, अन्यः कोऽपि अस्ति वा? अस्तु, धन्यवादः। आचार्य नमस्कार। धन्यवादः। नमस्ते। नमस्ते। अत्र मम लघु प्रश्नः अस्ति। भवतः लघु प्रश्नाः एव भवन्ति।
त्वं भवान् विषये अस्ति यदि इदानीमेव भवता उक्तं तत्र त्वं त्यज भवान् त्यजतु इति तत्र यदि वयं त्वं पदस्य प्रयोगं कुर्मः तत्र मया श्रुतं तत्र आदरः न अस्ति इति सत्यं वा कुत्र यदि वयं त्वम् इति त्वं तत्र गच्छ इति यदि वयं वदामः तत्र आदरः न अस्ति इति अस्ति वा? आमां सत्य तद् कथम् इत्युक्ते यदा हिन्दी भाषायां तुम्हारा इति वदति खलु इति तथैव ते आप इति वदन्ति सर्वजनानपि आप इति वदन्ति सत्यम् आपायि एवं तद् आदरार्थे तथा भवत् शब्दः यद्यपि एकवचने उच्यते भवान् तत्र रामायणे सा भवत् शब्दस्य प्रयोगमपि करोति सीता एवं तद् आदरार्थे अस्ति सः इत्युक्ते एकवचने अस्ति परन्तु भवतः प्रश्नः मया अवगतः इतोपि अस्ति चेत् अनन्तरं पृच्छतु किन्तु स्वामिनां चेत् वयं भवान् आगच्छतु इति न वदामः तदा स्वामिपादाः कृपया आगच्छन्तु भवन्तः आगच्छन्तु इत्येव वदामः तत्र विशिष्ट इतोपि यतः ते तु महासन्निधानं मठस्य स्वामिनः भवन्ति तादृशसन्दर्भे एकं द्वितीयं यद् भवान् उक्तवान् आदरः नास्ति लघुबालानां कृते अथवा अस्मदपेक्षया कनीयां सह ये सन्ति तेषां कृते वयं त्वत् युष्मत् शब्दस्य प्रयोगं कुर्मः इति एतदस्ति किन्तु अत्र कश्चन ऋषिः वा भगवान् वा यः कोऽपि ज्येष्ठः कनीयान् बोधितवान् स्यात् एतं श्लोकम् इति भवितुमर्हति त्यज दुर्जन संसर्गं भज साधु समागमम् इति एवं भवितुमर्हति अस्तु मम प्रश्नः यदि सामान्य सम्भाषणे वयं त्वं युष्मत् शब्दस्य प्रयोगः न इत्युक्ते कदाचित् केचन न इच्छन्ति महोदय किं भवान् एकवचने वदति इदानीं भगवान् तथा न वदति भगवन्तं प्रति सर्वेपि एकवचने एव वदन्ति एवं करो एवं कुरु इति वयं प्रार्थयामः भगवान् न तर्जयति अस्मान् भवती बहुवचने मां वदतु भगवान् न वदति किन्तु जनाः वदन्ति सामान्यतः जनाः इच्छन्ति गौरवं तदेक गौरवमिति तेषां मनसि अस्ति तथा आत्मीयता अस्ति चेत् एकवचने वार्तालापः भवति अन्यथा परन्तु वयम् इदानीं बालानां कृते किन्तु एतद् समरीत्या इदानीं वयं पुत्राणां कृतेपि भवत् शब्दस्य प्रयोगं कुर्मः कर्तुं शक्यते युष्मत् शब्दस्य किन्तु भवत् शब्दप्रयोगकरणे हानिः नास्ति यथा हिन्दीजनाः आप इति वदन्ति हानिः नास्ति तद् वक्तुं शक्यते किन्तु कुत्रचित् महोदय केवलं मम अनुभवं वदामि कुत्रचित् एवं भवति अत्यन्तम् आदरणीयः कश्चन मम परिचयं कारितवान् मम पार्श्वे मम पतिः आसीत् कुत्रचित् मया गतं काशीनगरं कथं सः परिचयं कारितवान् इत्युक्ते अहम् एका एव अस्मि एतेषां पत्न्यः इति परिचयं कारितवान् एतेषां पत्न्यः बहु विरोधाभासः असहजता भाति तत्र किं पत्न्यः कति सन्ति पतयः कति सन्ति अथवा एते मम पतयः इति वक्तव्यं वा एते मम पितरः इति कन्नडभाषायां नाम तन्देवर् बन्धुरु इति मानवगच्छति कन्नडं तत्र बहुवचनप्रयोगः भवति एतत् सर्वभारतीयभाषासु अपि भवति इति साक्षात् अनुवादं करोति पितरः इति तर्हि कति पितरः सन्ति इति एवं भवति किञ्चित् विरोधाभासः तदा पिता आगतः इत्येव पितृपादाः आगताः इति केचन वदन्ति अस्तु अङ्गीकुर्मः वयम् एवम् अस्ति ग्रन्थेषु अपि अभिनवगुप्तपादाः इति एवं गौरवेण वदामः वयं तत्र वक्तुं शक्यते अन्य सामान्य सम्भाषणे यद् किं वदामः एतादृश भाषा भवति खलु भाषितभाषा इति ग्रन्थभाषा अन्य भाषितभाषा एतत् सर्वं चलति एकवचनेपि वक्तुं शक्यते एवं किन्तु परन्तु कुत्रचित् एकवचनम् अत्यन्तं रमणीयं स्नेहं दर्शयति कुत्रचित् किन्तु यत्र बहुवचनम् अस्ति तत्र यदा यूयं
तत्र आम्। गच्छत इति तत्तु इत्युक्ते सम्यक् अस्ति। आदिमस्तरे तत्सर्वं पाठयितुं कष्टमिति अनन्तरं तु तत् स्टेप् गन्तव्यम् अस्माभिः पठनीयं युवां त्वं युवां यूयं गच्छत सर्वं पठनीयमेव किन्तु सम्भाषणे कति पदानां वयं प्रयोगं कुर्मः दिने? न न न आचार्ये मम प्रश्नः अस्ति अत्र त्वं तत्र गच्छ अपि यूयं तत्र गच्छत यूयं तत्र गच्छत तु सम्यक् अस्ति इति सम्यक् अस्ति तत्र आदरः अपि अस्ति इति अस्ति आमाम् अस्ति खलु? आमाम् अतः भवन्तः गच्छन्तु इति अपेक्षया यूयं गच्छत इति वक्तुं शक्यते न वक्तव्यम् इति नास्ति किन्तु मया एतदर्थम् उक्तं भवच्छब्दस्य प्रयोगः दशदिनेषु वयम् एतावत् पाठयितुं न शक्नुमः कष्टमस्ति संस्कृतम् इति द्वितीयदिने धावति सः तम् अनन्तरं तेन पठनीयमेव वक्तव्यं च यदि इच्छा अस्ति सा वदतु नाम तथा प्रयोगं करोतु सौन्दर्यं सुन्दरम् ताभ्याम् उभाभ्यां छात्राभ्याम् आगम्यते इति एवं कर्मणि प्रयोगः भिन्नभिन्नप्रयोगाः करणीयाः तदा एव कृतस्य अत एव शास्त्रगोष्ठी इत्यादिषु तादृशपदानि तादृश एतद् उच्यते तत्र प्रयोगः क्रियन्ते तत् श्रोतव्यं रमणीयं श्रोतुमेव अस्तु धन्यवादः महोदय अस्तु अद्यतन कक्षां समापयामः वयम् श्वः मिलामः पुनः सर्वेभ्यः धन्यवादः।